नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्य नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्य नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्य पठ्ठानपालि प्रथमो भागो धम्मानुलोमेत्तिकपठ्ठानं पच्चय उद्देश्य हेतुपच्चयो आरम्भनपच्चयो अधिपतिपच्चयो अनन्तरपच्चयो समनन्तरपच्चयो सहजातपच्चयो अन्यमन्यपच्चयो निश्चयपच्चयो उपनिश्चयपच्चयो पुरेजातपच्चयो पश्चाजातपच्चयो आसेवनपच्चयो कम्मपच्चयो विपाकपच्चयो आहारपच्चयो इन्द्रियपच्चयो छानपच्चयो मग्गपच्चयो संवयुक्तपच्चयो विपयुक्तपच्चयो अधिपच्चयो नत्थिपच्चयो विगतपच्चयो अविगतपच्चयोति पच्चय निर्देशो हेतुपच्चयोति हेतु संपयुक्तकानां धम्मानां तं समुत्थानानां च रूपाणां हेतुपच्चयेन पच्चयो आरम्भनपच्चयोति रूपायतनं चक्षुविज्ञानधातुया तं संपयुक्तकानां च धम्मानां आरम्भनपच्चयेन पच्चयो सद्दायतनं सोतविज्ञानधातुया तं संपयुक्तकानां च धम्मानां आरम्भनपच्चयेन पच्चयो गन्धायतनं घानविज्ञानधातुया तं संपयुक्तकानां च धम्मानां आरम्भनपच्चयेन पच्चयो रसायतनं जिह्वाविज्ञानधातुया तं संवयुक्तकानां च धम्मानां आरम्भनपच्चयेन पच्चयो कुट्टम्बायतनं कायविज्ञानधातुया तं संवयुक्तकानां च धम्मानां आरम्भनपच्चयेन पच्चयो रूपायतनं सद्दायतनं गन्धायतनं रसायतनं कुट्टम्बायतनं मनोधातुया तं संवयुक्तकानां च धम्मानां आरम्भनपच्चयेन पच्चयो सब्दे धम्मा मनोविज्ञानधातुया तं संपयुक्तकानां च धम्मानां आरम्भनपच्चयेन पच्चयो यं यं धम्मं आरभ्य ये धम्मा उपपद्यन्ते चित्तचेतसिका धम्मा ते धम्मा तेषां धम्मानां आरम्भनपच्चयेन पच्चयो अधिपतिपच्चयोति छन्दाधिपति छन्दसंपयुक्तकानां धम्मानां तं समुत्थानानां च रूपाणां अधिपतिपच्चयेन पच्चयो विरियाधिपति विरियसंपयुक्तकानां धम्मानां तं समुत्थानानां च रूपाणां अधिपतिपच्चयेन पच्चयो चित्ताधिपति चित्तसंपयुक्तकानां धम्मानां तं समुत्थानानां च रूपाणां अधिपतिपच्चयेन पच्चयो वीमंसाधिपति वीमंससंपयुक्तकानां धम्मानां तं समुत्थानानां च रूपाणां अधिपतिपच्चयेन पच्चयो यं यं धम्मं गरुं गत्वा ये धम्मा उपपद्यन्ते चित्तचेतसिका धम्मा ते धम्मा तेषां धम्मानां अधिपतिपच्चयेन पच्चयो अनन्तरपच्चयोति चक्षुविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानां च धम्मानां अनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानां च धम्मानां अनन्तरपच्चयेन पच्चयो सोतविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानां च धम्मानां अनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानां च धम्मानां अनन्तरपच्चयेन पच्चयो घानविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानां च धम्मानां अनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानां च धम्मानां अनन्तरपच्चयेन पच्चयो जिह्वाविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानां च धम्मानां अनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानां च धम्मानां अनन्तरपच्चयेन पच्चयो कायविज्ञानधातु तं संपयुक्तका च धम्मा मनोधातुया तं संपयुक्तकानां च धम्मानां अनन्तरपच्चयेन पच्चयो मनोधातु तं संपयुक्तका च धम्मा मनोविज्ञानधातुया तं संपयुक्तकानां च धम्मानां अनन्तरपच्चयेन पच्चयो पुरिमा कुशला धम्मा पश्चिमानं कुशलानं धम्मानां अनन्तरपच्चयेन पच्चयो पुरिमा कुशला धम्मा पश्चिमानं अव्यागतानं धम्मानां अनन्तरपच्चयेन पच्चयो पुरिमा कुशला धम्मा पश्चिमानं कुशलानं धम्मानां अनन्तरपच्चयेन पच्चयो पुरिमा कुशला धम्मा पश्चिमानं अव्यागतानं धम्मानां अनन्तरपच्चयेन पच्चयो पुरिमा अव्यागता धम्मा पश्चिमानं अव्यागतानं धम्मानां अनन्तरपच्चयेन पच्चयो पुरिमा अव्यागता धम्मा पश्चिमानं कुशलानं धम्मानां
अनन्तरवच्चैन वच्चयो पुरिमा पुरिमाभ्यागता धम्मा पश्चिमानं पश्चिमानं अकुशलानं धम्मानं अनन्तरवच्चैन वच्चयो ये सं धम्मानं अनन्तर ये धम्मा उपपज्जन्ति चित्तचेतसिका धम्मा ते धम्मा ते सं धम्मानं अनन्तरवच्चैन वच्चयो समनन्तरवच्चयोति चक्षुविज्ञानधातुतं संपयुक्तका च धम्मा मनोधातुयातं संपयुक्तकानं च धम्मानं समनन्तरवच्चैन वच्चयो मनोधातुतं संपयुक्तका च धम्मा मनोविज्ञानधातुयातं संपयुक्तकानं च धम्मानं समनन्तरवच्चैन वच्चयो सोतविज्ञानधातुतं संपयुक्तका च धम्मा मनोधातुयातं संपयुक्तकानं च धम्मानं समनन्तरवच्चैन वच्चयो मनोधातुतं संपयुक्तका च धम्मा मनोविज्ञानधातुयातं संपयुक्तकानं च धम्मानं समनन्तरवच्चैन वच्चयो खानविज्ञानधातुतं संपयुक्तका च धम्मा मनोधातुयातं संपयुक्तकानं च धम्मानं समनन्तरवच्चैन वच्चयो